అందరికీ నమస్కారం. నా పేరు ఆర్. దుర్గా శర్వాణి. నేను 8వ తరగతి చదువుతున్నాను. మా అమ్మ పేరు ఆర్. భాగ్యలక్ష్మి. మా నాన్న పేరు ఆనంద వెంకట హరిబాబు. మాకు భగవద్గీత నేర్పిస్తున్న టీచర్ రాధా టీచర్. ఈరోజు నేను భగవద్గీత M2 మాడ్యూల్ టెస్ట్ ఇవ్వబోతున్నాను. భవాన్ భీష్మశ్చ కర్ణశ్చ భవాన్ భీష్మశ్చ కర్ణశ్చ కృపశ్చ సమితింజయః అశ్వత్థామా వికర్ణశ్చ సౌమదత్తిస్తథైవ చ అన్యే చ బహవః శూరాः మదర్థే త్యక్తజీవితాः నానాశస్త్రప్రహరణాः సర్వే యుద్ధవిశారదాः అపర్యాప్తం తదస్మాకం బలం భీష్మాభిరక్షితం పర్యాప్తం త్వమేతేషాం బలం భీమాభిరక్షితం అయనేషు చ సర్వేషు యథాభాగమवस्थिताः భీష్మమేవాభిరక్షन्तు భవంతः సర్వ ఏవ హి తస్య సంజనయన్ హర్షం కురువృద్ధః పితామహः సింహనాదం వినద్యోచ్చైః శంఖం దద్మో ప్రతాపవాన్ తతః శంఖాశ్చ పణవానక గోముఖాః యావదేతాన్నిరీక్షేహం యావదేతాన్నిరీక్షేహం యోధుకామానवस्थितान् कर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्समानानवेक्षेहं एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युधे प्रियचिकीर्षवः सञ्जयः उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वार्थोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षितम् उवाच पार्थपश्चेतान् समवेतान् कुरूनिति तत्र पश्चात् स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वशुराजहृदश्चैव तस्मान्नर्हा वयं हन्तुम् तस्मान्नर्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्वर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव अहो बत महत् पापं कर्तुं व्यवसिता वयं यद्राजसुखलोभेन हन्तुं स्वजनमुद्यताः यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्ररणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जयः उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः. गुणत्रय विभागयोगं स्टार्ट् चेय్. ओम श्रीकृष्णाय परमात्मने नमः. श्रीमद्भगवद्गीता अथ चतुर्दशोऽध्यायः. गुणत्रयविभागयोगः. श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरुनन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदान् लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु परं दुःखम् अज्ञानं तमसः फलं सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहो तमसः भवतो गुणानेतानतीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्युचरा दुःखैः मुक्तो मृतमश्नुते. अर्जुनः उवाच कैर्लिङ्गैस्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचार कथं चेतान् त्रीन् गुणान्ति वर्तते. श्रीभगवानुवाच
ప్రకాశం చ ప్రవృత్తిం చ మోహమేవ చ పాండవ న ద్వేష్టి సంప్రవృత్తాని న నివృత్తాని కాంక్షతి ఉదాసీనవదాసీనః గుణర్యో న విచాల్యతే గుణా వర్తంత ఇత్యేవ योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रियाप्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः స్టాప్. तुल्यो मित्रारिपक्षयोः యజంతే సాత్వికా దేవాన్. यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः కర్షయంత. कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु आयुस्सत्त्वबलारोग्य सुखप्रीतिवर्धनाः रस्या स्निग्धासुरा हृद्याः అనుద్వేగకరం వాక్యం. अनुद्वेगकरं वाक्यं सत्यं प्रियहितं चेत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनःप्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमाणपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवं मूढग्राहेणात्मनो यत् पीडया क्रियते సద్భావే तपः సాధుభావే చ. सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सत्शब्दः पार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रत्यनो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। ఓకే నాన్న, చాలా బాగా చెప్పావు శర్వాణి. ఎక్కడ మిస్టేక్స్ లేదు, థ్యాంక్ ఒక యూ చోట మర్చిపోయావు అంతే, అది ఒక్కటే చిన్నది, ఒక్క కరెక్షన్. చాలా బాగా చెప్పావు. థ్యాంక్ ఓకే, యూ బాగా చెప్పాను నాన్న, ఓకే బాగా కీప్ ఇట్ అప్. థ్యాంక్ యూ